सविद्रुवः प्रसवपूनां नक्षत्रेण पवित्रेण सूरजस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य कामः पूरे तक्षकेयम् इदं पवित्तिधारणं कृत्वा भाले तिलकं कुर्याद्धिकं मानस्तोके तनये मानयायुखमानो गोखुमानो अस्वे गोरीरिखः मानो वीरान रुद्रभामिनो भद्रः भगवन्ता सदकृत्वा हवामहे ॐ मानो महन्तमुतमानो अर्भकं मान उक्षं तमुतमानुक्षितं मानो वधिः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः तत्रादौ हस्तक्षपुष्पाणि आदाय मंगलपाठान् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः।